श्रीगुरुभ्यो नमः। हरिः ओम्। अथ तर्कसंग्रहः। निधाय हृदि विश्वेशं विधाय गुरुवन्दनम् बालानां सुखबोधाय क्रियते तर्कसंग्रहः। द्रव्यगुणकर्म सामान्य विशेष समवाया भावाः सप्त पदार्थाः। तत्र द्रव्याणि पृथिव्यप्तेजो वायुवाकाशकालदिगात्ममनांसि न वैव रूपरसगन्धस्पर्शसंख्या परिमाणपृथक्त्व संयोग विभाग परत्व गुरुत्व द्रवत्व स्नेह शब्द बुद्धि सुख दुःखेच्छा द्वेष प्रयत्र धर्म धर्म संस्काराश्चतुर्विंशतिर्गुणाः। उत्क्षेपणापक्षेपणा कुञ्चन प्रसारण गमनानि पंचकर्माणि। परमपरञ्चेति द्विविधं सामान्यं नित्यद्रव्यवृत्तयो विशेषास्त्वनन्ता एव। समवायस्त्वेक एव अभावश्चतुर्विधः। प्रागभावः प्रध्वंसाभावोऽत्यन्ताभावो न्योन्याभावश्चेति। तत्र गन्धवती पृथिवी सा द्विविधा नित्या नित्या च। नित्या परमाणुरूपा अनित्या कार्यरूपा। पुनस्त्रिविधा शरीरेन्द्रिय विषय भेदात् शरीरमस्मदादीनाम् इंद्रियं गन्धग्राहकं घ्राणं तच्च नासाग्रवर्ती विषयो वृत्पाषाणादिः। शीतस्पर्शवत्य आपः ताद्विविधाः नित्या अनित्याश्च। नित्याः परमाणुरूपाः अनित्याः कार्यरूपाः। पुनस्त्रिविधाः शरीरेन्द्रिय विषय भेदात् शरीरं वरुणलोके इंद्रियं रसग्राहकं रसनं जिह्वाग्रवर्ती विषयः सरित्समुद्रादिः। उष्णस्पर्शवत्तेजः तच्च द्विविधं नित्यमनित्यं च। नित्यं परमाणुरूपं अनित्यं कार्यरूपं। पुनस्त्रिविधं शरीरेन्द्रिय विषय भेदात्
शरीरमादित्यलोके प्रसिद्धम् इन्द्रियं रूपग्राहकम् चक्षुः कृष्णताराग्रवर्ती विषयश्चतुर्विधः भौमदिव्यौदर्याकरजभेदात् भौमं वह्न्यादिकम् अबिन्धनं दिव्यं विद्युदादि भुक्तस्य परिणामहेतुरौदर्यम् आकरजं सुवर्णादि रूपरहितस्पर्शवान् वायुः सद्विविधः नित्यो नित्यश्च नित्यः परमाणुरूपः अनित्यः कार्यरूपः पुनस्त्रिविधः शरीरेन्द्रियविषयभेदात् शरीरं वायुलोके इन्द्रियं स्पर्शग्राहकं त्वक् सर्वशरीरवर्ते विषयो वृक्षादिकम्पनहेतुः शरीरान्तः सञ्चारी वायुः प्राणः स चैकोऽप्युपाधिभेदात् प्राणापानादिसंज्ञां लभते शब्दगुणकमाकाशम् तच्चैकं विभुनित्यं च अतीतादिव्यवहारहेतुः कालः स चैको विभुर्नित्यश्च प्राच्यादिव्यवहारहेतुर्दिक् सा चैका विभ्ये नित्या च ज्ञानाधिकरणमात्मा सद्विविधः परमात्मा जीवात्मा चेति तत्रेश्वरः सर्वज्ञः परमात्मैक एव जीवात्मा प्रतिशरीरं भिन्नो विभुर्नित्यश्च सुखाद्युपलब्धिसाधनमिन्द्रियं मनः तच्च प्रत्यात्मनेतत्वादनन्तं परमाणुरूपं नित्यं च चक्षुर्मात्रग्राह्यो गुणो रूपम् तच्च शुक्लनीलपीतरक्तहरितकपिशचित्रभेदात् सप्तविधम् पृथिवी जलतेजो वृत्ति तत्र पृथिव्यां सप्तविधम् अभास्वरशुक्रं जले भास्वरशुक्रं तेजसि रसनग्राह्यो गुणो रसः स च मधुराम्ललवणकटुकषायतिक्तभेदात् षड्विधः पृथिवी जलवृत्तिः तत्र पृथिव्यां षड्विधः जले मधुर एव घ्राणग्राह्यो गुणो गन्धः सद्विविधः सुरभिरसुरभिश्च पृथिवी मात्रवृत्तिः त्वगिन्द्रियमात्रग्राह्यगुणो स्पर्शः स च त्रिविधः शीतोष्णानुष्णाशीतभेदात् पृथिव्यप्तेजो वायुवृत्तिः तत्र शीतो जले उष्णस्तेजसि अनुष्णाशीतः पृथिवी वायुवोः रूपादिचतुष्टयं पृथिव्यां पाकजमनित्यं च अन्यत्रापाकजं नित्यमनित्यं च नित्यगतं नित्यम् अनित्यगतमनित्यम् एकत्वादिव्यवहारहेतुः संख्या सा नवद्रव्यवृत्तिः एकत्वादिपरार्धपर्यन्त एकत्वं नित्यमनित्यं च नित्यगतं नित्यम् अनित्यगतमनित्यम् द्वित्वादिकं तु सर्वत्र नित्यमेव मानव्यवहारासाधारणकारणं परिमाणं नवद्रव्यवृत्तिः तच्चतुर्विधम् अनुमहद्दीर्घं ह्रस्वं चेति
पृथग्व्यवहारासाधारणकारणं पृथक्त्वं सर्वद्रव्यवृत्तिः संयुक्तव्यवहारहेतुः संयोगः सर्वद्रव्यवृत्तिः संयोगनाशको गुणो विभागः सर्वद्रव्यवृत्तिः परापरव्यवहारासाधारणकारणे परत्वापरत्वे पृथिव्यादिचतुष्टयमनोवृत्तिनी ते द्विविधे दिक्कृते कालकृते च दूरस्थे दिक्कृतं परत्वं समीपस्थे दिक्कृतमपरत्वं ज्येष्ठे कालकृतं परत्वं कनिष्ठे कालकृतमपरत्वम् आद्यपतनासमवायिकारणं गुरुत्वं पृथिवीजलवृत्ति आद्यस्यन्दनासमवायिकारणं द्रवत्वं पृथिव्यप्तेजोवृत्ति तद्विविधं सांसिद्धिकं नैमित्तिकं चेति सांसिद्धिकं जले नैमित्तिकं पृथिवी तेजसोः पृथिव्यां घृतादावग्निसंयोगजं द्रवत्वं तेजसि सुवर्णादौ चूर्णादिपिण्डीभावहेतुर्गुणस्नेहः जलमात्रवृत्तिः श्रोत्रग्राह्यो गुणशब्दः आकाशमात्रवृत्तिः सद्विविधः ध्वन्यात्मको वर्णात्मकश्चेति तत्र ध्वन्यात्मको भेर्यादौ वर्णात्मकः संस्कृतभाषादिरूपः सर्वव्यवहारहेतुर्गुणो बुद्धिर्ज्ञानं सा द्विविधा स्मृतिरनुभवश्च संस्कारमात्रजन्यं ज्ञानं स्मृतिः तद्भिन्नं ज्ञानमनुभवः सद्विविधः यथार्थो अयथार्थश्च तद्वति तत्प्रकारकोऽनुभवो यथार्थः यथा रजते इदं रजतमिति ज्ञानं सैव प्रमेत्युच्यते तदभाववति तत्प्रकारकोऽनुभवो अयथार्थः यथा शुक्ताविदं रजतमिति ज्ञानं सैवाप्रमेत्युच्यते यथार्थानुभवश्चतुर्विधः प्रत्यक्षानुमित्युपमिति शाब्दभेदात् तत्करणमपि चतुर्विधम् प्रत्यक्षानुमानोपमानशब्दभेदात् असाधारणं कारणं करणं कार्यनियतपूर्ववृत्तिकारणं कार्यं प्रागभावप्रतियोगी कारणं त्रिविधं समवायिनिमित्तभेदात् यत्समवेतं कार्यमुत्पद्यते तत्समवायिकारणं यथा तन्तवः पटश्च स्वगतरूपादेः कार्येन कारणेन वा सहैकस्मिन्नर्थे समवेतं सत् कारणमसमवायिकारणम् यथा तन्तुसंयोगः पटस्य तन्तुरूपं पटरूपस्य तदुभयभिन्नं कारणं निमित्तकारणम् यथा तुरीवेमादिकं पटस्य तदेतत्त्रिविधकारणमध्ये यदसाधारणं कारणं तदेव करणम् तत्र प्रत्यक्षज्ञानकरणं प्रत्यक्षम् इन्द्रियार्थसन्निकर्षजन्यं ज्ञानं प्रत्यक्षम् तद्विविधं निर्विकल्पकं सविकल्पकं चेति तत्र निष्प्रकारकं ज्ञानं निर्विकल्पकं
यथेदं किञ्चिदिति सप्रकारकं ज्ञानं सविकल्पकं यथाडित्थोऽयं ब्राह्मणोऽयं श्यामोऽयमिति प्रत्यक्षज्ञानहेतुरिन्द्रियार्थसन्निकर्षः षड्विधा संयोगः संयुक्तसमवायः संयुक्तसमवेतसमवायः समवायः समवेतसमवायः विशेषणविशेष्यभावश्चेति चक्षुषा घटप्रत्यक्षजनने संयोगः सन्निकर्षः घटरूपप्रत्यक्षजनने संयुक्तसमवायः सन्निकर्षः चक्षुः संयुक्ते घटे रूपस्य समवायात् रूपत्वसामान्यप्रत्यक्षे संयुक्तसमवेतसमवायः सन्निकर्षः चक्षुः संयुक्ते घटे रूपं समवेतं तत्र रूपत्वस्य समवायात् श्रोत्रेण शब्दसाक्षात्कारे समवायः सन्निकर्षः कर्णविवरवर्त्याकाशस्य श्रोत्रत्वात् शब्दस्याकाशगुणत्वात् गुणगुणिनोश्च समवायात् शब्दत्वसाक्षात्कारे समवेतसमवायः सन्निकर्षः श्रोत्रसमवेते शब्दे शब्दत्वस्य समवायात् अभावप्रत्यक्षे विशेषणविशेष्यभावः सन्निकर्षः घटाभाववद्भूतलमित्यत्र चक्षुः संयुक्ते भूतले घटाभावस्य विशेषणत्वात् एवं सन्निकर्षषट्कजन्यं ज्ञानं प्रत्यक्षं तत्करणमिन्द्रियं तस्मादिन्द्रियं प्रत्यक्षप्रमाणमिति सिद्धम् इति प्रत्यक्षप्रमाणम्।